तस्येषा नो यदन्येनातिरोहति एतावानस्य महिमातोऽध्यायांश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्व उदेत्पुरुषः पादोऽस्येह भवत्पुनः ततो विश्वन्व्यक्रामत्साशनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यदिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मः शरद्धभिः तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्दिव्यात् सर्वहुतः संवृतं वृषदाज्यम् अशूंस्तांश्चक्रे वायव्यानारण्याग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतरजः सामानि जग्निरे छन्दांसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावो हजग्निरे तस्माज्जाता अजावयः यत्पुरुषं व्यदतुः कतिधाभ्यकल्पयन् मुखं किमस्य कौ बाहू का ऊरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुरायुज्ञः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीष्णोर्द्योः समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात्तथा लोकान् अकल्पयन् सप्तास्यासन् परिरजस्त्रिः सप्तसविधः कृताः देवा यज्ञिन्तन् गाना अबध्नन् पुरुषं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकम्